आबकारी नीतौ अभियुक्तस्य दिल्ल्याः उपमुख्यमन्त्रिणः मनीष सिसोदियायाः आपद्विषयाः वर्धिताः। मनीष सिसोदियाः ट्वीट सन्देशे लिखितवान् यत् केन्द्रीयान्वेषणाभिकरणस्य अधिकारिणः अद्य तस्य वित्तकोशसम्बद्धस्य भण्डारोपकक्षस्य आगमिष्यन्ति निरीक्षणाय। एतन्मध्ये भारतीय जनता पार्टी इति दलं सिसोदियायाः त्यागपत्राय याचनालग्नम्। केन्द्रीयः गृह सहकारिता मंत्री अमित शाहः अद्य प्राप्स्यति दिल्ली आरक्षि मुख्यालयम्। गृहमंत्री आरक्षि नीति संबंधे 2024 इत्येतत् वर्षपर्यन्तां कार्यप्रणालीम् अथ आगामिनी G20 इत्येतस्मिन् सम्मेलने दृष्टिगतां सुरक्षा योजनां समेत्य अनेकेषु विषयेषु विधास्यति समीक्षाम्। प्रधानमन्त्रिणः आर्थिक परामर्शदातृपरिषदा अद्य नवदेहल्यां इंडिया एट 100 इत्येतदर्थं प्रतिस्पर्धात्मकीं कार्ययोजनां प्रसारयिष्यति। अत्र भारतस्य स्वतन्त्रतायाः शताब्दवर्षपर्यन्तं दिङ्निर्देशाः सन्ति सम्मिलिताः। एतस्योद्देश्यं 47-उत्तर-2000 भारतस्य विकसितदेशस्य वर्तते निर्माणरूपम्। विदेशमन्त्री एस जयशंकरः प्रोक्तवान् यत् भारत-चीन-सम्बन्धेभ्यः सकारात्मकमार्गाय पारस्परिक संवेदनशीलता, पारस्परिक सम्मानं, पारस्परिकं हितं च इत्येते त्रयः विषयाः सन्ति महत्त्वपूर्णाः। संयुक्त राष्ट्र महासभायाः अध्यक्षः अब्दुल्ला शाहिदः भारतप्रवासे। अत्र एतेन महामारीरोध प्रसंगे भारतस्य महत्वपूर्णा भूमिका अभिस्वीकृता, अथ च भारतं दुनिया की फार्मेसी इति रूपेण प्रतिपादितम्। पाकिस्ताने अतिवृष्ट्या जलप्लवेन च सहस्राधिकाः जनाः मृताः, अथ च 33 लाख संख्याकाः जनाः सन्ति प्रभाविताः। भारतीय प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना शोकः अभिव्यक्तः। IMF इत्येतेन पाकिस्तानाय विस्तरकोश सुविधा कार्यक्रमः पुनरारम्भाय अनुमतः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। दिल्ल्याः उपमुख्यमन्त्री मनीष सिसोदियाः ट्वीट सन्देशे लिखितवान् यत् केन्द्रीयान्वेषणाभिकरणस्य अधिकारिणः अद्य तस्य वित्तकोशसम्बद्धस्य भण्डारणोपकक्षस्य निरीक्षणाय आगमिष्यन्ति। सममेव सिसोदियाः एतदपि प्रतिपादितवान् यत् तत्र न किमपि अनुचितं प्राप्स्यन्ति। ध्यानास्पदं यत् आम आदमी पार्टी इत्येतस्य दलस्य नेता मनीष सिसोदियाः तेषु 15 जनेषु अस्ति ये दिल्ली आबकारी नीतेः कार्यान्वयने सम्प्राप्तानाम् अनियमिततानां सम्बन्धे प्राथमिकी रूपे समङ्किताः सन्ति। सिसोदियाः उक्तवान् यत् केन्द्रीयान्वेषणाभिकरणस्य स्वागतम्। अन्वेषणे मया समग्रपरिवारेण च पूर्णसहयोगः प्रदास्यते। एतन्मध्ये भारतीय जनता पार्टी इति दलं सिसोदियायाः त्यागपत्राय याचनालग्नं वर्तते। केन्द्रीयः गृह सहकारिता मंत्री अमित शाहः अद्य दिल्ली आरक्षि मुख्यालयं प्राप्स्यति। स्वीय निरीक्षण कार्यक्रमावधौ विभिन्नेषु महत्वपूर्ण विषयेषु उच्चाधिकारिभिः सह समीक्षोपवेशनस्य अध्यक्षताम् अपि करिष्यति। केन्द्रीयः गृहमन्त्री आरक्षि नीति सम्बन्धे 2024 इत्येतत् वर्षपर्यन्तां कार्यप्रणालीम् अथ आगामिनी G20 इत्येतस्मिन् सम्मेलनं दृष्टिगतां सुरक्षा योजनां समेत्य अनेकेषु विषयेषु समीक्षां विधास्यति। एतस्मिन् अवसरे राष्ट्रमण्डलक्रीडासु अथ विश्व आरक्षि क्रीडा प्रतियोगितासु विजेतारः आरक्षिकर्मिणः अपि सम्मानिताः भविष्यन्ति। प्रधानमन्त्रिणः आर्थिक परामर्शदातृपरिषदा अद्य नवदिल्ल्यां इंडिया एट 100 इत्येतदर्थं प्रतिस्पर्धात्मकीं कार्ययोजनां प्रसारयिष्यति। अत्र भारतस्य स्वतन्त्रतायाः शताब्दिवर्षपर्यन्तं दिङ्निर्देशाः सम्मिलिताः सन्ति। एतस्योद्देश्यं 47-उत्तर-2000 भारतस्य विकसितदेशस्य निर्माणरूपं वर्तते। अत्र अर्थव्यवस्थायाः नीतिगतलक्ष्यानि, सिद्धान्तं, दृष्टिकोणं च सम्मिलितम्। इंडिया एट 100 इति समारोहे परिषदः अध्यक्षः डॉ. बिबेक देबरॉयः, सदस्यः संजीव सान्यालः,
G20 इत्येतस्य शेरपा अमिताभकान्तः च समुपस्थिताः भविष्यन्ति। विदेशमंत्री डॉक्टर सुब्रमण्यम जयशंकरः प्रोक्तवान् यत् सीमस्थितिः भारत-चीन-देशयोः भविष्यगतसम्बन्धानाम् आधारभूता भविष्यति। एशिया सोसाइटी पॉलिसी इंस्टीट्यूट इत्येतस्य उद्घाटनावसरे समायोजितं समारोहं सम्बोधयता विदेशमन्त्रिणा संयुक्तराष्ट्रे परिष्कारं, क्षेत्रीय सहयोगं, संपर्कं, एशिया क्षेत्रे विरोधानां प्रबन्धनं च समेत्य नैकेषु महत्वपूर्णप्रकरणेषु विचाराः प्रकटिताः। विदेशमन्त्री उक्तवान् यत् एशियायाः आगामि भविष्यत् अनेकदृष्ट्या निकटभविष्ये भारत-चीनयोः सम्बन्धेषु निर्भरं वर्तते। असौ प्रोक्तवान् यत् सकारात्मकमार्गाय पारस्परिकसंवेदनशीलता, पारस्परिकसम्मानं, पारस्परिकं हितं च इति एते त्रयः विषयाः महत्वपूर्णाः सन्ति। प्रधानमंत्री श्री नरेंद्र मोदी गतदिने भारतीय विदेश सेवायाः 20-1-20 इत्येतत् सत्रसम्बद्धस्य अधिकारिप्रशिक्षुभिः सह मेलनं कृतवान्। प्रधानमन्त्रिणा अधिकारिणः समाहूताः यत् ते आत्मविकासाय, देशस्य प्रगत्यै च उपयोगिनः कथं स्युः, अथ एतदर्थम् अग्रिम 25 वर्षेषु योजना अपि भवेत्। प्रधानमंत्री कार्यालयीय वक्तव्यानुसारेण भारतीय विदेश सेवायाः 20-1-20 सत्रसम्बद्धाः प्रशिक्ष्वधिकारिणः लोककल्याण मार्गस्थे प्रधानमन्त्रिणः निवासे प्रधानमन्त्रिणा सह मेलनं कृतवन्तः। प्रधानमंत्री प्रशिक्ष्वधिकारिभ्यः वर्धापयन् उक्तवान् यत् सम्प्रति वैश्विकमञ्चे भारतस्य प्रातिनिध्यं कर्तुम् अवसरः उपलप्स्यते। प्रधानमंत्री स्थूलधान्य संबद्धेषु विषयेषु अधिकारिभिः सह सविस्तरम् अपि चर्चितवान्। भारतीय जनता पार्टी इति दलस्य राष्ट्रीय अध्यक्षः जगत प्रकाश नड्डा त्रिपुरायाः राजधान्याम् अगरतलायां जनसभां सम्बोधयन् प्रोक्तवान् यत् जनजातिसमुदायस्य उत्थानाय भाजपा दलं सदैव संलग्नं वर्तते। श्री नड्डा उक्तवान् यत् प्रथमवारं भारतशासने जनजातीय समाजाय एतादृशं महत् प्रतिनिधित्वं प्रधानमन्त्रिणा नरेंद्र मोदिना प्रदत्तम्। अद्य केन्द्र सर्वकारे 5 जनजातीय समुदाय सम्बद्धाः केन्द्रीय मन्त्रिणः अथ त्रिपुरा शासने अपि 5 मन्त्रिणः सम्मिलिताः सन्ति। श्री नड्डा प्रतिपादितवान् यत् पूर्व प्रधानमन्त्री अटल बिहारी वाजपेयी वर्यः सर्वप्रथमं देशे पृथक् जनजातीय मन्त्रालयस्य स्थापनां कृतवान् आसीत्। भारत सरकार में इतना ज्यादा प्रतिनिधित्व सरकार में जनजाति समाज को दिया तो नरेंद्र मोदी जी ने दिया। आज एनडीए की सरकार में 8 ट्राइबल मिनिस्टर हैं और त्रिपुरा में 5 मंत्री ट्राइबल हैं और वह जनजाति समाज को रिप्रेजेंट करते हैं। भारत रत्न अटल बिहारी वाजपेयी थे, किसी ने सुध नहीं ली जनजातियों की, किसी ने इनकी चिंता नहीं की। अगर ट्राइबल मिनिस्ट्री, अगर जनजाति मंत्रालय जनजाति भाइयों के विकास के लिए किसी ने भी स्थापित किया तो वो भारत के भारत रत्न अटल बिहारी वाजपेयी जी प्रधानमंत्री थे जिन्होंने इसकी चिंता की। नड्डा प्रोक्तवान् यत् प्रधानमंत्री नरेंद्र मोदी देशस्य स्वतन्त्रतायाः अमृतकाले श्रीमतीं द्रौपदी मुर्मू वर्यां देशस्य सर्वोच्चपदे पदासीय जनजातीय समुदायं गौरवान्वितं कृतवान्। भारत के यशस्वी प्रधानमंत्री ने जनजाति समाज को अमृतकाल के अवसर में 75 साल की आजादी के पश्चात भारत के सर्वोच्च पद पर अगर किसी को बैठाने का काम किया है तो वो जनजाति महिला आदरणीय श्रीमती द्रौपदी मुर्मू को वहां पर सुशोभित किया देश के सर्वोच्च पद पर। संयुक्त राष्ट्र महासभायाः अध्यक्षः अब्दुल्ला शाहिदः
भारतप्रवासे अस्ति। प्रवासावसरे तेन महामारीरोधप्रसङ्गे भारतस्य महत्त्वपूर्णा भूमिका अभिस्वीकृता, अथ च भारतं दुनिया की फार्मेसी इति रूपेण प्रतिपादितम्। तेन उक्तं यत् भारतेन विश्वस्मिन् सर्वतः दूरस्थितेभ्यः अपि अनेकेभ्यः देशेभ्यः सहायता प्रदत्ता। वैश्विकनिकाये भारतस्य महत्त्वपूर्णां भूमिकां ख्यापयन् अब्दुल्ला शाहिदः उक्तवान् यत् भारतदेशः न केवलं दक्षिणैशिया क्षेत्राय अपितु सर्वेभ्यः शान्तिप्रियलोकतन्त्रेभ्यः गर्वस्रोतत्वेन संवृत्तः। अब्दुल्ला शाहिदः गतसोमवासरे विदेशमन्त्रिणा एस जयशंकरेण सह अपि मिलितवान्, अथ संयुक्तराष्ट्रे सहयोगसहितम् अनेकेषु प्रमुखविषयेषु चर्चितवान्। संयुक्तराष्ट्रे भारतस्य स्थायी प्रतिनिधिः रुचिरा कम्बोजः प्रतिपादितवती यत् भारतं भेदभावरहितं राजनीतिकरणं पूर्वानुबन्धनानुसारेण सीरियादेशीयान् जनान् सम्पूर्णे देशे प्रभावी मानवीयसाहाय्यस्य आह्वानं कुर्वदस्ति। मध्यपूर्वस्थितौ संयुक्तराष्ट्रमहासभायाः संक्षिप्तीकरणचर्चान्तर्गतं भारतस्य स्थायी प्रतिनिधिः अवदत् यत् दूतविशेषः सर्वैः पक्षैः संलग्नाय राजनीतिकप्रक्रियायाः सौविध्यीकरणाय सङ्कल्पः 2050 इत्यन्तर्गतं प्रयासरतः अस्ति। पाकिस्ताने अतिवृष्ट्या जलप्लवेन च सहस्राधिकाः जनाः मृताः, अथ च 33 लक्षसंख्याकाः जनाः प्रभाविताः सन्ति। लक्षाधिकाः जनाः भोजनात् स्वच्छपेयजलात् वञ्चिताः जाताः। तत्र आर्थिकसङ्कटस्थितौ प्रधानमन्त्रिणः शहबाज शरीफस्य नेतृत्वयुतस्य प्रशासनस्य आह्वानानन्तरम् अन्ताराष्ट्रियसहायता अधुना प्राप्यमाना अस्ति। भारतीय प्रधानमन्त्रिणा श्री नरेन्द्र मोदिनापि पाकिस्ताने जलप्लवेन जाते विनाशे शोकः अभिव्यक्तः। प्रधानमन्त्री श्री नरेन्द्र मोदी ट्वीट सन्देशे अलिखत् यत् पाकिस्ताने जलप्लवेन जातं विनाशं दृष्ट्वा अत्यन्तं दुःखम् अभवत्। पीडितान् व्रणितान् अथ च एतस्यां प्राकृतिकापदि प्रभावितान् सर्वान् लोकपरिवारान् प्रति स्वकीयाः हार्दिकीः संवेदनाः प्रकटयामः। शीघ्रञ्च सामान्यस्थितये आशां कुर्मः इति। तत्रैव IMF इत्यस्य अन्ताराष्ट्रियमुद्राकोषस्य कार्यकारी निदेशकमण्डलेन सोमवासरे पाकिस्तानाय विस्तरकोषसुविधा कार्यक्रमः पुनरारम्भाय अनुमतः। एतेन आर्थिकसङ्कटापन्नं पाकिस्तानं सप्तमे अष्टे च चरणरूपेण 1.17 अर्बुद अमेरिकीय डॉलर मितात्मकः राशिः प्राप्स्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।